श्रीसूर्यमण्डलाष्टकम्। नमः सवित्रे जगदेश चक्षुषे जगत्प्रसूते स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने यनमण्डलम् दीप्तिकरम् विशालम् रत्नप्रभं तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणम् च पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलम् देवगणैः सुपूजितम् विप्रैस्तुतं भावनमुक्तिकोविदम् तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपम् समस्ततेजोमयदिव्यरूपम् पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं गूढमते प्रबोधम् धर्मस्य वृद्धिं कुरुते जनानाम् यत्सर्वपापक्षयकारणम् च पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं व्याधिविनाशदाक्षम् यदृग्यजुःसामसु सम्प्रगीतम् प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गा यद्योगिनो योगजुषां च सङ्घा पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं सर्वजनेषु पूजितम् ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकल्पक्षयकारणम् च पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं विश्वसिजां प्रसिद्धा मुत्पत्तिरक्षा प्रलय प्रगल्भम् यस्मिन् जगत्संहरतेऽखिलम् च पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपथानुगम्यम् पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यनमण्डलं वेदविदा स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं वेदविदोपगीतम् यद्योगिनां योगपथानुगम्यम् तत्सर्ववेदं प्रणमामि सूर्यम् पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गा यद्योगिनो योगजुषां च सङ्घा पुनातु मां तत्सवितुर्वरेण्यम् यनमण्डलं सर्वजनेषु पूजितम् ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकल्पक्षयकारणम् च
पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसिजां प्रसिद्धा मुत्पत्तिरक्षा प्रलय प्रगल्भम् यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यनमण्डलं वेदविदा स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेदं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं मण्डलाष्टतयं पुण्यं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। जय श्री कृष्ण। प्रिय दर्शकों, यदि आपको हमारा यह स्तोत्र अच्छा लगा हो तो इस स्तोत्र को लाइक कीजिएगा और हमारे चैनल को सब्सक्राइब करना ना भूलिएगा। समय समय पर आपको हमारी ऐसे ही दिव्य दिव्य स्तोत्र प्राप्त होते रहेंगे। जय श्री कृष्ण। बहुत बहुत धन्यवाद।